पिशाचयोः प्रतीकारः। चम्पकपुर्यां शूरसेनः नाम युवकः निवसति स्म। बाल्ये एव तदीयौ मातापितरौ दिवङ्गतौ आस्ताम्। किञ्चित्कालं मातुलः तं पोषितवान्, किन्तु दौर्भाग्यवशात् सोऽपि दिवङ्गतः। अतः शूरसेनः अनाथः जातः। ग्रामीणाः एव तस्य पालपोषणं कृतवन्तः। गच्छता कालेन शूरसेनः यदा प्राप्तवयस्कः जातः, तदा सः सुदृढकायः धैर्यवान् युवकः अभवत्। शूरसेनस्य ग्रामः एव गृहम्। ग्रामीणाः एव तस्य मातापितरः। यदि ग्रामे कस्यचित् अपि गृहे कोऽपि कार्यक्रमः स्यात्, तर्हि शूरसेनः आह्वानं विनापि स्वयमेव तत्र गत्वा कार्ये निरतः भवति स्म। अल्पोऽपि लोपः यथा न भवेत्, तथा श्रद्धया कार्यं करोति स्म। रात्रौ सर्वेषां क्षेत्राणि क्रूरजन्तुभ्यः रक्षति स्म। अजादीन् एव न, वृकान् अपि सः धैर्येण सम्मुखीकरोति स्म। अपायात् अपि भीतः न भवति स्म। अतः ग्रामीणाः तस्य प्रशंसां कुर्वन्ति स्म। शूरसेनः वस्तुतः अपि महाशूरः इति। एकदा तद्ग्रामीणः पण्डितः अनिलशास्त्री तम् आहूय अवदत्, अये शूरसेन, ग्रामसीमायां स्थिते तिन्त्रिणीवृक्षे एषु दिनेषु उभौ पिशाचौ वासम् आरब्धवन्तौ इति भवता ज्ञायते वा न वा इति अहं न जानामि। तौ पिशाचौ नगरतः आगच्छतः जनान् बहुधा पीडयतः। अतः समग्रः ग्रामः ताभ्यां भीतः अस्ति। अन्यच्च ग्रामस्थं योगिनी देवी मन्दिरं प्रति श्वः राजा आगमिष्यति। अहं चिन्तयामि यत् तौ पिशाचौ राज्ञः अशुभं किमपि कर्तुम् अर्हतः इति। कथमपि तं निवारणीयम्, अन्यथा अस्माकं ग्रामस्य महती अपकीर्तिः भविष्यति। महाशूरः भवान् केनापि उपायेन तयोः पीडां निवारयतु। यदि भवान् तत् करोति, तर्हि अहं राजास्थाने भवते उद्योगं दापयेयम् इति। शूरसेनः शास्त्रिवर्यस्य वचनं श्रद्धया श्रुत्वा अवदत्, पण्डितवर्य, अहम् एतस्मिन् ग्रामे सुखेन वसामि, अतः राजास्थाने मम उद्योगः न आवश्यकः। तथापि राज्ञः अपायः यथा न सम्भवेत्, तथा व्यवस्थाचिन्तनम् अस्माकं धर्मः। राजा सपरिवारम् अस्माकं ग्रामान् आगमिष्यति इति तु महते सौभाग्याय। अतः योग्या रक्षणव्यवस्था अस्माभिः चिन्तनीया एव। भवान् पिशाचपीडाविषये निश्चिन्तः भवतु। अहं तयोः विषये यथायोग्यं करिष्यामि इति। शूरसेनः तस्यां रात्रौ तीन्त्रिणीवृक्षस्य समीपे गुल्मे निलीय स्थितवान्। अनतिदूरे स्थितस्य शिथिलकूपस्य पार्श्वे तेन उभौ पिशाचौ दृष्टौ। तयोः एकः दुर्बलकायः उन्नतः च आसीत्, अपरः स्थूलः वामनः च आसीत्। तौ परस्परवार्तालापं कुरुतः स्म। उन्नतः पिशाचः अवदत्, आवां यस्य सुन्दरसरोवरस्य तीरे वसावः स्म, तं प्रदेशं प्रति राजा मृगयार्थं ससैन्यम् आगमनम् आरब्धवान्। एकान्तवासभङ्गस्य कारणतः आवाभ्यां तत् स्थलं त्यक्तव्यम् अभवत्। एतस्मिन् च अप्रशस्ते स्थले वासः करणीयः अभवत्। एतद्विषये प्रतीकारसाधनार्थं सुसमयः प्राप्तः अस्ति आवाभ्याम्। श्वः राजा एतं ग्रामं प्रति आगच्छन् अस्ति इति। युक्तम् उक्तं भवता। न केवलं राजानम्, अपि तु तत्परिवारम् एव आवां नाशयाव इति अवदत् स्थूलपिशाचः।
यदा राज्ञः रथः ग्रामपरिसरे स्थितस्य पर्वतस्य मूलभागं प्राप्नोति तदा अहं पर्वतशिखरात् महतीं शिलां पातयिष्यामि। तदा रथस्थाः सर्वे प्राणैः वियुक्ताः भविष्यन्ति इति अवदत् उन्नतपिशाचः। यदि कथञ्चित् राजा सजीवम् अग्रे गच्छेत् तर्हि अहं पूजामण्डपे अग्निं योजयिष्यामि, राजानं सपरिवारं भस्मीकरिष्यामि इति अट्टहासपूर्वकम् अवदत् स्थूलपिशाचः। यदि राजा एतस्मात् अपायद्वयात् अपि रक्षितः भवेत् तर्हि किं वा करणीयम् आवाभ्याम् इति प्रश्नम् उद्भावितवान् उन्नतपिशाचः। क्षणकालं विचिन्त्य स्थूलपिशाचः अवदत्, यावत् प्रतीकारः सिद्धः न भवति तावत् मौनेन न स्थातव्यम् आवाभ्याम्। अपायद्वयात् अपि राजा यदि रक्षितः स्यात् तर्हि भवान् राज्ञः ताम्बूलपात्रे विषकीटत्वं प्राप्य निवसतु। राजा भोजनानन्तरं यदा ताम्बूलपात्रम् उद्घाटयिष्यति तदा भवान् तस्य हस्तं दृष्ट्वा विषेण तं मारयतु। अहं च विषसर्पत्वं प्राप्य राज्ञ्याः पुष्पपात्रे रहस्यरूपेण स्थास्यामि। राज्ञी यदा पुष्पस्वीकरणार्थं पुष्पपात्रे हस्तं प्रसारयिष्यति तदा दशनेन अहं तां मारयिष्यामि इति। अहो, अपूर्वः उपायः चित्तितः भवान्। एवं क्रियते चेत् राजा मरणं प्राप्स्यति इति तु निश्चितम्। आवयोः प्रतीकारेच्छा सफला जाता एव इति वदन् उच्चैः आहसत् उन्नतपिशाचः। ततः तौ सन्तोषातिरेकेण नृत्यम् आरब्धवन्तौ। अनन्तरदिने शूरसेनः ग्रामात् बहिः स्थितवान्। राज्ञः रथः यदा आसन्नः तदा हस्तसङ्केतेन तं स्थगितवान्। ततः स्वस्य नामादिकम् उक्त्वा अग्रे पर्वतसमीपे अपायसम्भावना अस्ति, अतः पर्वतमूलं यदा प्राप्यते तदा हठात् रथस्य वेगः वर्धनीयः। राज्ञः अपायः कोऽपि यथा न भवेत् तथा विशेषजागरूकता आश्रयणीया इति सूचितवान्। एतत् श्रुत्वा राजा मन्त्रिणः मुखं प्रश्नार्थकदृष्ट्या दृष्टवान्। तदा मन्त्री अवदत्, एतस्य प्रदेशस्य विशेषपरिचयः ममापि नास्ति, अतः एषः युवकः यथा वदति तथा करणं वरम् इति। शूरसेनेन यथा उक्तं तथैव कृतवान् सारथिः। पर्वतमूलं यदा प्राप्तं तदा झटिति वेगं वर्धितवान् सः। अतः पिशाचेन पातितायाः शिलायाः पतनात् पूर्वम् एव राज्ञः रथः अग्रे अगच्छत्। राजा अपायात् रक्षितः जातः। सर्वे एतां घटनां दृष्ट्वा आश्चर्यचकिताः। शूरसेनेन एषा अपायसम्भावना कथं पूर्वम् एव ज्ञाता इत्यपि ते आश्चर्यं प्राप्तवन्तः। राजा कृतज्ञतावचनानि अवदत्। सेनापतिः मन्त्री च राजानं सूचितवन्तौ यत् एतस्य सम्माननं करणीयम् इति। राजा सम्मतिं सूचितवान्। एतदनन्तरं रथं ग्रामं प्राविशत्। ग्रामीणाः राजपरिवारस्य स्वागतार्थम् एकां वेदिकां रचितवन्तः आसन्। तदुपरि राज्ञः, राज्ञ्याः, राजकुमार्याः च उपवेशनार्थम् उन्नतानि आसनानि स्थापितानि आसन्। यदा राजा पत्नीपुत्रीभ्यां सह वेदिकाम् आरोढुम् उद्युक्तः तदा शूरसेनः तत्र आगत्य, महाराज, भवन्तः वेदिकाम् आरुह्य आसनेषु मा उपविशन्तु। इतः आरुह्य ततः झटिति निर्गच्छन्तु, अन्यथा महती विपत्तिः सम्भवेत् इति निवेदितवान्। स्थूलः पिशाचः वेदिकायाः अधः उपविश्य राज्ञः वेदिकारोहणम् एव प्रतीक्षमाणः आसीत्। तदा राजा, राज्ञी, राजकुमारी च वेदिकायाः उपरि
पदं स्थापितवन्तः तदा सः पिशाचः वेदिकायां महान्तम् अग्निं योजयित्वा अवदत्, राजा सपरिवारं विनश्यतु इति। किन्तु तावता राजा, राज्ञी, राजकुमारी च अपरपार्श्वे वेदिकातः निर्गताः आसन्, अतः अग्निज्वाला तान् न अस्पृशत्। क्षणमात्रेण वेदिका तु भस्मसात् जाता। ग्रामे हाहाकारः उत्पन्नः। एषा घटना कथं घटिता इति केनापि न ज्ञातम्। सर्वे आश्चर्येण स्तब्धाः। एतां घटनां दृष्ट्वा मन्त्री, सेनापतिः च शूरसेने सन्देहं प्राप्य राजानम् उक्तवन्तौ, प्रभो, भवतः प्राणापायः अस्ति इति अवसरद्वये अपि एतेन तरुणेन पूर्वम् एव ज्ञातम् आसीत्। एषः कश्चन मायावी कुतन्त्री वा स्यात्। यावत् वस्तुस्थितिः स्पष्टा न भवति तावत् एतस्य कारागारे स्थापनं वरम् इति। तथैव भवतु इति अवदत् राजा। सैनिकाः यावत् शूरसेनं बन्धुं गतवन्तः तावता ग्रामाधिकारी राजानम् अवदत्, प्रभो, अहम् एतम् आबाल्यात् जानामि। एषः अनाथः किन्तु महापरोपकारी। अन्येषां साहाय्याचरणम् एतस्य स्वभावः। मन्त्रतन्त्रादीनाम् एतस्य च न कोऽपि सम्बन्धः इति। तदा शूरसेनः शान्तस्वरेण राजानम् अवदत्, महाराज, द्वयोः पिशाचयोः कारणतः अद्य रात्रौ भवतः राज्ञ्याः च प्राणापायस्य सम्भावना अस्ति। यदि अहं भवद्भ्यां सह स्याम् तर्हि अपायं निवारयितुं शक्नुयाम् इति। तदा मन्त्री असूचयत्, महाप्रभो, एतं वयं राजभवनं नयाम। एतेन यथा उच्यते तथा यदि अपायः सम्भवेत् तर्हि एषः एव खलु रक्षणोपायं सूचयेत्। अपायविषये उपेक्षा अनुचिता इति। राजा एतत् अङ्गीकृतवान्। ततः शूरसेनः राजपरिवारेण सह राजधानीम् अगच्छत्। आपतिष्यतः अपायस्य निवारणार्थं मन्त्री, सेनापतिः च तस्यां रात्रौ राजभवने एव स्थितवन्तौ। रात्रौ भोजनं समाप्य राजा यदा ताम्बूलपात्रम् उद्घाटयितुम् उद्युक्तः तदा शूरसेनः झटिति आगत्य ताम्बूलपात्रं राज्ञः हस्तात् स्व्यकरोत्। अतः राजा विषजन्तुदंशनतः रक्षितः जातः। अत्रान्तरे शूरसेनेन लक्षितं यत् राज्ञी पुष्पस्वीकरणार्थं पुष्पपात्रे हस्तं प्रसारयन्ती अस्ति इति। शूरसेनः उच्चस्वरेण राज्ञीं तस्मात् कार्यात् निवार्य धावन् गत्वा पुष्पपात्रस्य पिधानम् अकरोत्। अतः राज्ञी सर्पदंशनात् रक्षिता जाता। एतत् सर्वं सर्वे यदा आश्चर्येण पश्यन्तः आसन् तदा शूरसेनः राजानम् उद्दिश्य, महाराज, भवान् सैनिकान् आज्ञापयतु यत् ताम्बूलपात्रं पुष्पपात्रं च षट्पादगभीरतायुक्ते गर्ते निखननीयम् इति। तयोः अन्तः पिशाचौ स्तः। तौ राजपरिवारस्य नाशनार्थं कृतसङ्कल्पौ आस्ताम् इति उक्त्वा पिशाचकथां श्रावितवान्। शूरसेनस्य वीरतां परोपकारतां च दृष्ट्वा राजपरिवारीयाः सर्वे अतीव सन्तुष्टाः अभवन्। राजकुमारी अवदत्, तात, शूरः अयम् अस्माकं देशस्य सेनाधिपतिः स्यात् इति। राज्ञी अवदत्, महाबुद्धिमान् एषः अस्माकं देशस्य मन्त्री भवेत् इति। स्वस्वपदस्य विपत्तिं ज्ञात्वा सेनापतिः, मन्त्री च उक्तवन्तौ, महाराज, सर्वगुणसम्पन्नः, धीरः, बुद्धिमान् एषः युवराज्ञीं परिणीय यदि देशस्य उत्तराधिकारी भवेत् तर्हि एव वरं स्यात् इति। राजा यथा पूर्वं शिरः चालयन् स्वस्य सम्मतिम् असूचयत्। राजा स्वयं चिन्तने सर्वथा असमर्थः।
अन्ये यत् वदन्ति तत् विना चिन्तनम् अङ्गीकरोति सः। एतादृशस्य जनस्य समीपे क्षणकालं स्थितिः अपि अपायकरी इति विचिन्त्य शूरसेनः ततः उत्थाय राजानं विनयेन नमस्कृत्य प्रभो अहं क्षन्तव्यः। अस्वस्थस्य पितुः दर्शनार्थं मया त्वरया गन्तव्यम् अस्ति इति उक्त्वा ततः निर्गतवान्। कथा समाप्ता।